चतुर्दश सर्गः। अत संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरंगमे सरैवाश्चोत्तरे तीरे राज्ञो यज्ञो व्यवर्तत ऋष्यशृङ्ग पुरस्कृत्य कर्म चक्रोर्द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवत् याजका वेदपारगाः यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः चक्रुश्च विधिवत् सर्वम् अधिकं कर्म शास्त्रतः अभिपूज्य तदा हृष्टा सर्वे चक्रुर्यथा विधि प्रातःसवनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवद्दत्तो राजा चाभिषूतो नगः माद्यं दिनं च सवनं प्रावर्तत यथा क्रमं तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा यथा ब्राह्मणपुङ्गवाः आह्व्याञ्चक्रिरे तत्र शक्रादीन् विभूधोत्तमान् ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः गीतिभिर्मधुरैस्निग्धैर् मन्त्राह्वानैर्यथार्हतः होतारो दधुरावाह्य हविर्भागान् दिवौकसां न चाहुतमभूत्तत्र स्खलितं वा न किञ्चन दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे न तेष्वः सुश्रान्तो वा क्षुधितो वा न दृश्यते न विद्वान् ब्राह्मणः कश्चिन् नाशतानोचरस्तथा ब्राह्मणा भुञ्जते नित्यं नातवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते दीयतां दीयतामन्नं वासांसि विविधानि च एते सञ्चोदितास्तत्र तथा चक्रुरणेकषः अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत् तदा नानादेशादनुप्राप्ताः पुरुषा स्त्रीगणास्तथा अन्नपानैः सुविहितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्ता स्म भद्रं ते इति सुश्रावराघवः स्वलङ्कृताश्च पुरुषा
ब्राह्मणान् पर्यवेषयन् उपासन्ते च तानन्ये सुमृष्टमणिकुण्डलाः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुसुवाग्मिणो धीराः परस्परजिगीषया दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदिताः नाषडङ्गविधत्रासीन् नाव्रतो नाबहुश्रुतः सदस्यास्तस्य वैराज्ञो नावादकुशलो द्विजः प्राप्ते योपोच्छ्रये तस्मिन् षड्बैल्वाकादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मातकमयोधिष्ठो देवदारुमयस्तथा द्वावेव तत्र विहितो बाहुव्यस्तपरिग्रहौ कारिता सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृता भवन् एकविंशतियोपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिर्येकैकं समलङ्कृताः विन्यस्ता विधिवत् सर्वे शिल्पिभिः सुकृता दृढाः अष्टाश्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजिताः सप्तर्ष्यो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथान्यायं कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलै शिल्पकर्मणि सच्चित्यो राजसिंहस्य सञ्चितकुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवस्तत्तदुद्दिश्य दैवतम् उरगापक्षिणश्चैव यथाशास्त्रं प्रचोदिताः शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेवैतन्नियुक्तं शास्त्रतस्तदा पशूनां त्रिशतं तत्र योपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य कौसल्यातं हयं तत्र परिचर्य समन्ततः कृपाणैर्विससारैनं त्रिभिः परमया मुदा पतत्रीणा तदा सार्धं सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होताध्वर्युस्तथोद्गाता
हस्तेन समयोजयन् महिष्या परिवृत्याथ वावातामपरान्तथा पतत्रिणस्तस्य वपामुद्यत् पतत्रेणस्तस्य वपामुद्धृत्य नियतेन्द्रियः ऋत्विक्परमसम्पन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्णुदन् पापमात्मनः हयस्य याणि चाङ्गाणि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ता षोडशर्त्विजः लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्रयोऽश्वमेधसङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टो मम हस्तस्य प्रथमं परिकल्पितम् उक्त्यं द्वितीयं सङ्ख्यातम् अतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहिताशास्त्रदर्शनात् ज्योतिष्ठोमायुषे चैवम् अतिरात्रौ च निर्मितौ अभिजिद्विश्वजिच्चैवम् आप्तोर्यामौ महाक्रतुः प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा क्रतुं समाप्यतो तदा न्यायतः पुरोषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्ररुष्टो भूत् श्रीमान्निक्ष्वाकुनन्दनः ऋत्विजस्त्वभ्रुवन् सर्वे राजानं गतकिल्बिषं भवानेव महीं कृत्स्नामेको रक्षितु मर्हति न भूम्या कार्यमस्माकं न हि शक्तास्मपालने रता स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रयं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्च नृपश्रेष्ठ धरण्यानप्रयोजनम् एवमुक्तो नरपते ब्राह्मणैर्वेदपारगैः गवांशतसहस्राणि दश तेभ्यो दधौ नृपः दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणम्
ऋत्विजस्तु ततः सर्वे प्रदधुः सहिता वसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायत कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्योचोर्मुदिता भृशं ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मैचेत् याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः प्रणाममखरारोत्तेषां हर्षव्याकुलितेन्द्रियः तस्याशिषोत विविधा ब्राह्मणे समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रत तथेति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राज्यंश्चत्वारस्ते कुलोद्वहाः सत्तस्य वाक्यं मधुरं निशम्य प्रणाम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तं ऋष्यशृङ्गं पुनरप्युवाच इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे चतुर्दश सर्गः